வெங்கடநாதியாச்சாரியிலபுரம் தேவநாதனை பத்தி எழுதின அற்புதமான கிரந்தம் சயம் அப்படின்னு பிராகிருதத்திலையும் அச்சுத சதகம் அப்படின்னு பெயரிடப்பட்ட கிரந்தம் இது ஐம்பத்தி ஒன்றாவது ஸ்லோகம் स्थिरिवेङ्कटनाहजो कयितक्युयसि हसवदन्तसतन्तोयन्तारिवजो महसन्निच्छेयु सहि सयं हि ययं मी मानमये सामच्छर धम्बासु आभयामरिस्वलोभमु सन्ति न मोहसुया दोषादासा न सच्छतुः भक्तानम् मानमदीर्ष्यामत्सर तम्बासूयापयामर्ष लोभमुखाः दृश्यन्ते न मोहसुधाः दोषादासानम् सत्यतव भक्तानाम् जानमयी कियरमुहे कालोऽशयलोपितान कलिवित्तारो जेतुहपयमि भवना कलीनाय वयि नयरवयेत्तानम् येषां मतिर्इतरमुखी कालः स खलोऽपि तेषां कलिविस्तारः ये तव नास्ति कलि नागपति नगरपते तेषाम् अच्छासन्न विनासा अच्छुय तावये भक्तजने भत्त जने मोखरुईन सुमग्य मूडातिय हयर मंदलं मी रचित्तम् अध्यासन्न विनासा अच्छुद भक्तजने मोक्षरुचीनां सुमार्गे मूढादिवसगरमण्डल इव चित्रं नितुडियदुम्मानघना निर्मलगुणकटियतारया पफारा बासन्तभक्तिजोण्ठा नयसच्च पुरन्ति न ह निहातुः भक्ताधुर्मानखनाः बासमान बासमानभक्तिच्योत्स्नाः न त सत्यस्फुरन्ते नभो निभास्तव भक्ताः नहु जम भी सयं मिगयी�। नाय सच्चापयं भुयं तुः पवन्नानं। खली आन विज्या छोगं। सिख्का सुधंत, किंखरानव लहुई। सिख्का सुधंत, किंखरानव न खलु यमविषये खपिः न त सत्यपथां भुजं तव प्रपन्नानां स्खलितानाम् अपि यथा योग्यम् शिक्षा सिद्धान्त किङ्कराणाम् इव भुयङ्गि हंसन तत्ता अक्षन्ति तुच्च चलने अच्युय पभ्रत्त वम्मह रसासाया कर्मघति दोष दुःखिताः कृतान्त भ्रुकुटी भुजङ्गी दर्शन त्रस्ताः अर्चन्ति तव चरणौ कृष्ट मन्मतरसा स्वाताः आलक्कयितुहचलने अच्छुयविहिनापि अच्छना आयरिया चाये कन्ति पयुत्ता चे संवसयम् सिरेन पठिकेन्द्रसितम् आलघती तव अच्छुतविधिनाभ्यर्चनाचरिता यैकान्तिप्रयुक्ता सेषामिव स्वयम् शिरसा प्रतिगृह्नासिता दुहमुहजोन्हा धाविय मानस सियन्तपवह संनिह भागे अच्छुयनमुयसि भक्ते तव मुखज्योत्स्नात्रापित मानसशिकान्तप्रवाहसंनिभबाष्पान् अच्युतनमुञ्चसि भक्तान् कथम्बकोलनिभकण्टकायमान निजाङ्गान् शरनागयसच्च गहीयसायस गयसङ्घातु भक्ता जन्ति तुमं येप तुल्लहं यरे शरणागत सत्य निर्भैराः शाश्वत धर्मा यान्तित्वाम्येव दुर्लभमितरैकी अहिबिन यरिन्धतु मम् आसन्नं विगयनम् वसयि दुःखेच्छम् विषयेषु विलघ्नता दूरन्ता विनलहन्ति डोलन्तमना

वेदांत प्रवे नमः